ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमो नय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्ये ओं नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः। मुगिलचर्ल वेणुगोपाल दत्तात्रेय स्वामिने ओं राम मं जामय ओं राम दों त्रं ओं नमः शिवाय वेणु दत्तात्रेय नमः। ओम ऐं द्रौ ब्रूं श्रीं वेणुदत्तलक्ष्मी देव्यै नमो। ओं ह्रीं रां विष्णुदत्तये नमः। कमलाल श्रीमेरुचक्रमा नमः। ओम श्रीमात्रे नमः। ओम श्री मोहोल्ललिताम्बा नमः। ओम श्री सरस्वत्यै नमः। सिद्ध सरस्वती स्तोत्रम सौंदर्य माधुर्य सुधा समुद्र विनिद्र पद्मासन सन्निविष्टाम् चञ्चद्विपञ्चीकलनादमुग्धां शुद्धां ददेन्तर्विसरत्सुगन्धाम् श्रुतिस्मृतिस्तत्पदपद्मगन्धि प्रभामयं वाङ्मयमस्तपारम् यत्कोणकोणाभिनिविष्टविष्निष्टम् रामम्बिकां सर्वसितां श्रिता स्मः। न कान्दिसीकं ब्रवीतोतिवेलं तं कौशिकं संस्पृहये निशातं सौवसावित्रसारस्वतद्वामदाम पश्यम् सत्यं तपो ब्राह्मणमद्रियेतम् श्रीशारदां प्रार्थितसिद्धविद्यां श्रीशारदाम्बोजसगोत्रनेत्रां श्रीशारदाम्बोजविनीज्यमानां श्रीशारदां कामुजनिं भजामि। अनुजनिं भजामि। चक्राङ्गराजाञ्जितपादपद्मां पद्मालयाभ्यच्चिवब्धिता सुस्मितश्रीः मितश्रिया वर्षिता सर्वकामां वामाविदे पूरयतां प्रियहानां प्रियं नः। बाहो रमाया किल कौशिकोऽसौ हंसो भवत्याः प्रथितो विविक्ता जगद्विधातुर्महिषि त्वमस्मान् विदेहि सभ्यान्न हि मातरिभ्यान्। स्वच्छव्रतः स्वच्छचरित्रचंचुंतुः स्वच्छान्तरः स्वच्छसमस्तवृत्तिः स्वच्छं भवत्या प्रपदं प्रपन्नः स्वच्छे त्वयि ब्रह्मणि जातु यातु। रवीन्दुवग्निद्युतिकारिदीप्रं सिंहासनं सन्ततवाद्यगानं विदीपयन्मातृकधामयामः कारुण्यपूर्णामृतवारिवाहम्। शुभ्रां शुभ्रसरोजमुग्धवदनां शुभ्राम्बरालङ्कृतां शुभ्राङ्गीं शुभशुभ्रकास्य विशदां शुभ्रस्रगाशोभिनीं शुभ्रोद्दामललामधाममहिमां शुभ्रान्तरङ्गागतां शुभ्राभ्राम्भयहारि भावभरितां श्रीभारतीं भावये। मुक्तालङ्कृतकुन्तलान्तसरणिं रत्नालिहारावलिं काञ्चीकान्तिवलग्नवलयां वज्राङ्गुलीयाङ्गुलिं लीलाचञ्चललोचनाञ्चलचलल्लोकेशलोलालकां कल्यामाकलयेति वेलमतुलां
वित्कल्पवल्लीकलां प्रयतो धारयेद्यस्तु सारसत्वमियं स्तवं सारस्वतं तस्य महा प्रत्यक्षमचिदमचिराद् भवेत् वाग्बीजसम्पुटं स्तोत्रं जगन्मातुः प्रसादजम् शिवालये जपन्मत्यः प्राप्नुयात् बुद्धिवैभवम् सूर्यग्रहे प्रजपितः स्तवः सिद्धिकरः परः वारणस्यां पुण्यतीर्थे सद्यो वाञ्छितदायकः पादाम्भोजे सरस्वत्याः शङ्कराचार्यभिक्षुणा काशीपीठाधिपतिना गुम्फिता स्रक्समर्पिता इति काशीपीठाधीश्वर जगद्गुरु शंकराचार्य स्वामी श्रीमहेश्वरानंद सरस्वती विरचितं श्रीसिद्ध सरस्वती स्तोत्रं संपूर्णम्। ओम सरस्वत्यै नमः। ओम सरस्वत्यै नमः। ओम శ్రీ సరస్వతి స్తోత్రం ఒకటో భాగం. సరస్వతీ నమస్తుభ్యం వరదే కామరూపిణి విద్యారంభం కరిష్యామి సిద్ధిర్భవతు మే సదా పద్మపత్ర విశాలాక్షి పద్మకేసరవర్ణిని నిత్యం పద్మాలయా దేవి లయేం దయాం దేవి सा मां पातु सरस्वती सरस्वतीं सत्यवासां सुधां सुसमग्रविग्रहां स्फटिकाक्षस्रजं पद्मं पुस्तकं च सुखं करैः चतुर्भिर्दतीं देवीं चन्द्रबिम्बसमाननां वल्लभामखिलार्दानां वल्लकीवादनप्रीत्यां भरतीं भावये देवीं भाषाणामधिदेवतां भावितां हृदये सद्भिः भाविनी परमेष्टिनः चतुर्भुजां चन्द्रवर्णां चतुराननवल्लभाम् आराधयामि वाणीं ताम् आश्रितार्थप्रदायिनीं वन्दप्रसूनरदनां मन्दस्मितसुभाननां गन्धर्वपूजितां वन्दे नीरजासनवल्लभां या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मृडत्वं च हरे देवी त्राहि मां शरणागतम् इति श्री सरस्वती स्तोत्रं ఒకటో భాగం సంపూర్ణం। ఓం శ్రీ సరస్వతీ దేవ్యై నమః। श्री सरस्वती देव्यै नमः। श्री सरस्वती देव्यै नमः। श्री सरस्वती स्तोत्रं రెండవ భాగం। रविरुद्र पितामह विष्णुनुतं हरिचन्दन कुङ्कुम पंकयुतं मुनिवृन्द गजेन्द्र समानयुतं तव नौमि सरस्वती पादयुगम्। रविरुद्र पितामह विष्णुनुतं हरिचन्दन कुङ्कुम पंकयुतं मुनिवृन्द गजेन्द्र समानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्ध सुधाहिमदामयुतं शरदम्बरबिम्ब समानकरं बहुरत्न मनोहर कान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्ज विभूषित भूतिभवं भवभाव विभाषित भिन्न पदं
प्रभुचित्तसमाहित साधुपदं तव नौमि सरस्वती पादयुगं भवसागरमज्जनभीतिनुतं प्रतिपादित सन्ततिकारमिदं विमलाजिकशुद्ध विशुद्धपदं तव नौमि सरस्वती पादयुगं मतिहीन जनाश्रय पादमिदं सकलागमभाषित भिन्नपदं परिपूरित विश्वमनेक भवं तव नौमि सरस्वती पादयुगं परिपूर्ण मनोरथ धाम निधिं परमार्थ विचार विवेक विधिं सुरयोषित सेवित पादतलं नव नव तव नौमि सरस्वती पादयुगं सुरमौलिमणिद्युतिशुभ्रकरं विषयादि महाभयवन्नहरं निजकान्ति विलेपित चन्द्रशिवं तव नौमि सरस्वती पादयुगं गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वित सत्यपदं कमलोदर कोमलपादतलं तव नौमि सरस्वती पादयुगं त्रिसन्ध्ययो जपे नित्यं जले वापि स्थले स्थितः पाठमात्रात् भवेत् प्राज्ञो ब्रह्मनिष्ठः पुनः पुनः इति श्री सरस्वती स्तोत्रं రెండవ భాగం సంపూర్ణం। ఓం శ్రీ సరస్వతీ దేవ్యై నమః। ఓం శ్రీ సరస్వతీ దేవ్యై నమః। ఓం శ్రీ సరస్వతీ దేవ్యై నమః। శ్రీ సరస్వతీ స్తోత్రం మూడవ భాగం మధ్యగరిష్యే నమః। కుందాలజ్యుతిబంధహాస సుముఖీ రాజేందుబింబాననా మల్లీతల్లజమాలతి సుమనసాం సౌభాగ్యపాటచ్చరే పుల్లేందీవర బృంద షట్పద తపః సందోహ సందేహ హృద్వేణీకా విధి సుందరీ మమ భవేదానంద సందోహిని యత్పాదాంబుజ సేవయైవ న ససురో లోకః సమత్యాసురో వాగౌన్నత్యమగాహత శృతివతో వీథీషు యా గీయతే యా శ్వేతాంబుజమధ్యవాసరసికాయా నమ్రరక్షామణి దాతుః కాపి కుటుంబినీ వితరతా సా నిర్వృతిం నోతులాం కస్తూరీగణసారగంధలహరీ సంవాసితో రస్తలాత్ సంవీతా పుటకాశ పుష్ప సదృశక్షౌమాం సుకేనానిశం పుస్తం హస్తచతుష్టయే జపపటే జపభటే శస్తాం సుకేం వల్లకే బిభ్రాణా గృహిణీ విదాతురవతాన్నః సేవయా తోషితాన్ శుభ్రం దభ్రవలగ్నమభ్రతనుతే దభ్రప్రబోధప్రదం విభ్రాంతే భ్రమదం తపస్య సతతం తస్తైర్విజైర్విభ్రమైః శబ్ద బ్రహ్మమయే జగత్యనితరాపేక్షాధికారక్రియం కించిత్ కుంచిత కేశమధ్యజయతే స్రష్టోద్భువిష్టం మహః ఇది శ్రీ సరస్వతీ స్తోత్రం మూడవ భాగం సంపూర్ణం। ఓం శ్రీ సరస్వతీ దేవ్యై నమః। ఓం శ్రీ సరస్వతీ దేవ్యై నమః। శ్రీ సరస్వతీ స్తోత్రం అగస్త్యకృతం। యా కుందేందు తుషారహారధవళాయా శుభ్రవస్త్రావృతా యా వీణావరదండమండితకరా యా శ్వేతపద్మాసనా యా బ్రహ్మాచ్యుత శంకర ప్రభృతిభిర్దేవైః సదా పూజితా सा मां पातु सरस्वती भगवती निःशेषजाड्यापः दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिनिभैरक्षमालां ददाना हस्तेनैकेन पद्मं
శితమపి చ సుఖం పుస్తకం చాపరేణ భాసాకుందేందు శంకస్ఫటికమణినిభా భాసమానా సమానా సామే వాగ్దేవతేయం నివసతు వదనే సర్వదా సుప్రసన్నా సురాసురై సేవిత పాద పంకజా करे विराट कमनीय पुस्तका विरिंचि पत्नी कमलासन स्थिता सरस्वती नृत्यतु वाचि मे सदा सरस्वती सरसिज केसर प्रभा तपस्विनी सित कमलासन प्रिया घनस्तनी कमल विलोल लोचना मनस्विनी भवतु वर प्रसादिनी सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा सरस्वती नमस्तुभ्यं सर्वदेवी नमो नमः शान्तरूपे शशिधरे सर्वयोगे नमो नमः नित्यानन्दे निराधारे निष्कलायै नमो नमः विद्याधरे विशालाक्षि शुद्धज्ञाने नमो नमः शुद्धस्फटिकरूपायै सूक्ष्मरूपे नमो नमः शब्दब्रह्मि चतुर्हस्ते सर्वसिद्ध्यै नमो नमः मुक्तालङ्कृत सर्वाङ्गै मूलाधारे नमो नमः मूलमन्त्रस्वरूपायै मूलशक्त्यै नमो नमः मनोन्मनि महायोगे वागीश्वरि नमो नमः वाग्मयी वरदहस्तायै वरदायै नमो नमः वेदायै वेदरूपायै वेदान्तायै नमो नमः गुणदोष विवर्जिन्यै गुणदीप्त्यै नमो नमः सर्वज्ञाने सदानन्दे सर्वरूपे नमो नमः सम्पन्नायै कुमार्यै च सर्वज्ञेते नमो नमः योगानार्य उमादेव्यै योगानन्दे नमो नमः दिव्यज्ञानत्रिनेत्रायै दिव्यमूर्त्यै नमो नमः अर्धचन्द्रजटाधारी चन्द्रबिम्बे नमो नमः चन्द्रादित्यजटाधारी चन्द्रबिम्बे नमो नमः अनुरूपे महारूपे विश्वरूपे नमो नमः अणिमाद्यष्टसिद्धायै आनन्दायै नमो नमः ज्ञानविज्ञानरूपायै ज्ञानमूर्ते नमो नमः नानाशास्त्रस्वरूपायै नानारूपे नमो नमः पद्मदा पद्मवंशा च पद्मरूपे नमो नमः परमेष्ठै परामूर्त्यै नमस्ते पापनाशिनी महादेव्यै महाकाल्यै महालक्ष्मी नमो नमः ब्रह्म विष्णु शिवायै च ब्रह्मणार्यै नमो नमः कमलाकर पुष्पा च कामरूपे नमो नमः कपाली कर्मदीप्तायै कर्मदायै नमो नमः सायं प्रातः पठे नित्यं षण्मासात् सिद्धिरुच्यते सौरव्याघ्रभयं नास्ति पठतां शृण्वतामपि इत्थं सरस्वती स्तोत्रमगस्य मुनिवाचकम् सर्वसिद्धिकरं नृणां सर्वपापप्रणाशनम् इति अगस्त्य मुनि प्रोक्त श्री सरस्वती स्तोत्रं सम्पूर्णम्। ओम सरस्वती देव्यै नमः। ओम सरस्वती देव्यै नमः। श्री सरस्वती स्तोत्रं याज्ञवल्क्यकृतं। नारायण उवाच वाग्देवताया स्तवनं श्रूयतां सर्वकामदं महामुनिर्याज्ञवल्को येन तुष्टावतां पुरा गुरुपाप गुरुशापाश्च मुनिर्हत विद्यो बभूवः तदा जगाम दुःखार्तो रविस्थानं च पुण्यदम् संप्राप्य तपसा सूर्यं कोणार्के दृष्टिगोचरे दृष्टाव सूर्यं शोकेनारुरोध च पुनः पुनः सूर्यस्तं पाठयामास वेद वेदाङ्गमीश्वरः उवाच स्तूहि वाग्देवीं भक्त्या च स्मृतिहेतवे समित्युक्ता दीननाथो ह्यं तद्दानं जगामसः
मुनिस्नात्वा चतुष्टावा भक्तिनम्रात्मकन्धरः। याज्ञवल्क्य उवाच कृपां कुरु जगन्मातर्मामेवं हत तेजसं गुरुपशापात् स्मृतिभ्रष्टं विद्याहीनं च दुःखितं ज्ञानं देहि स्मृतिं देहि विद्यां विद्यादिदेव ते प्रतिष्ठां कवितां देहि शक्तिं शिष्यप्रबोधिकां शक्तिं च सच्चिष्यं सुप्रतिष्ठितं प्रतिभां सत्सभायां च विचारक्षमतां शुभां लुप्तां सर्वां दैवशान्नवं कुरु पुनः पुनः यथाङ्कुरं जनयति भगवान् योगमायया। ब्रह्मस्वरूपा परमा ज्योतिरूपा सनातनी सर्वविद्यादिदेवी या तस्यै वाण्यै नमो नमः। यया विना जगत्सर्वं सजीवन्मृतं सदा ज्ञानादिदेवी या तस्यै सर्वसरस्वत्यै नमो नमः। यया विना जगत्सर्वं मूकमुन्नतवत्सदा यवागधिष्ठातृदेवी या तस्यै वाण्यै नमो नमः। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभा वर्णादिदेवी या तस्यै चाक्षरायै नमो नमः। विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च एकं त्वं गीयसे सद्भिर्भारत्यै ते नमो नमः। यया विनात्र संख्या कृत्संख्यां कर्तुं न शक्नुते कालसंख्यास्वरूपाया तस्यै देव्यै नमो नमः। व्याख्यास्वरूपाया देवी व्याख्याधिष्ठातृदेवता ब्रह्मसिद्धान्तरूपाया तस्यै देव्यै नमो नमः। स्मृतिशक्तिर्ज्ञानशक्तिर्बुद्धिशक्ति स्वरूपिणी प्रतिभा कल्पना शक्तिर्या च तस्यै नमो नमः। सनत्कुमारो ब्रह्माणं ज्ञानं प्रपच्छ यत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा जगामः भगवानात्मा श्रीकृष्ण ईश्वरः उवाच सत्तमं स्तोत्रं वाड्या इति विधिं तदा स चतुष्टावतां ब्रह्मा चाज्ञया परमात्मनः चकार तत्प्रसादेन तदा सिद्धान्तमुत्तमम्। यदाप्यनन्तं प्रपच्छ ज्ञानमेकं वसुन्धर बभूव मूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा त्वाञ्च चतुष्टावा सन्त्रस्तः कश्यपाज्ञया ततश्चकार सिद्धान्तं निर्मलं प्रभवञ्जनं व्यासः पुराणसूत्रं च समपृच्छत वाल्मीकिं मौनीभूतः सस्मार त्वामेव जगदम्बिकां तदा चकार सिद्धान्तं तद्वरेण मुनीश्वरः सप्राप निर्मलं ज्ञानं प्रमादध्वंसकारणम्। पुराणसूत्रं श्रुत्वा स व्यासः कृष्णकलोद्भवः त्वां शिशेवे च दध्यौ च शतवर्षं च पुष्करे तदा तत्त्वोपरं प्राप्य स कवीन्द्रो बभूवः। तदा वेदविभागं च पुराणानि चकारः यदा महेन्द्रे प्रपच्छ तत्त्वज्ञानं शिवाशिवं क्षणं त्वामेव संचिन्त्य तस्यै ज्ञानं ददौ विभुः। प्रपच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं हर्वर्षसहस्रं च तत्त्वं दध्यौ च पुष्करे तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम्। उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम् अध्यापिताश्च यै शिष्या यैरधीतं मुनीश्वरै ते च त्वां परिसङ्चिन्त्य प्रवर्तन्ते सुरेश्वरी। त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैत्येन्द्रैश्च सुरैश्चापि ब्रह्मविष्णुशिवादिभिः जडीभूतः सहस्रास्यः पञ्चवक्त्रश्चतुर्मुखः यां स्तोतुं किमहं
स्तौमीतामेकास्येन मानवः इत्युक्त याज्ञवल्क्यश्च भक्तिनम्रात्मकन्दरः गन्धरः कंदरः प्रणनाम निराहारो रुरोध च मुहुर्मुहुः तदा ज्योतिस्वरूप सा स्वरूपा सा तेना दृष्ट्वाप्युवाच तं कवीन्द्रो भवेत्युक्त्वा वैकुण्ठं च जगामः याज्ञवल्क्यं कृतं वाणी स्तोत्रं यत् संयतः पठेत् स कवीन्द्रो महावाग्मी बृहस्पति समो भवेत् महामुमुक्षश्च दुर्मेधा वर्षमेकञ्च यः पठेत् स पण्डितश्च मेधावी सुकविश्च भवेत् ध्रुवम् इति श्रीब्रह्मवैवर्त्ये महापुराणे प्रकृतिखण्डे नारदनारायण संवादे याज्ञवल्क्योक्त वाणीस्तवनं नाम पंचमोऽध्यायः सम्पूर्णम्। ॐ सरस्वती देव्यै नमः। ॐ सरस्वती देव्यै नमः। ॐ सरस्वती देव्यै नमः। श्री सरस्वती स्तोत्रं रुद्रयामले बृहस्पतिकृतम्। बृहस्पतिरुवाच सरस्वती नमस्यामि चेतनां हृदि संस्थितां कण्ठस्थां पद्मयोनिं त्वां ह्रीङ्कारां सुप्रियां सदा मतिदां वरदां चैव सर्वकामफलप्रदां केशवस्य प्रियां देवीं वीणाहस्तां वरप्रदां मन्त्रप्रियां सदा हृद्यां कुमतिध्वंसकारिणीं स्वप्रकाशां निरालम्बामज्ञानतिमिरापहां मोक्षप्रियां शुभां नित्यां सुभगां शोभनप्रियां पद्मोपविष्टां कुण्डलिनीं शुक्लवस्त्रां मनोहराम् आदित्यमण्डले लीनां प्रणामि जनप्रियां ज्ञानाकारां जगद्दीपां भक्तविघ्नविनाशिनीं इति सत्यं स्तुता देवी वागीशेन महात्मना आत्मानं दर्शयामास शरदिन्दुसमप्रभां सरस्वत्युवाच वरं वृणीष्व भद्रं त्वं यत्ते मनसि वर्तते। बृहस्पतिरुवाच प्रसन्ना यदि मे देवी परं ज्ञानं प्रयच्छ मे। श्रीसरस्वत्युवाच दत्तं ते निर्मलं ज्ञानं कुमतिध्वंसकारकं पुत्राणि स्तोत्रेणानेन मां भक्त्या ये स्तुवन्ति सदा नराः लभन्ते परमं ज्ञानं मम तुल्यपराक्रमाः कवित्वं मत्प्रसादेन प्राप्नुवन्ति मनोगतं त्रिसंज्ञं प्रयतो भूत्वा यस्थिमं पठते नरः तस्य कण्ठे सदा वासं करिष्यामि न संशयः इति श्रीरुद्रयामले श्री बृहस्पतिकृत श्री सरस्वती स्तोत्रं सम्पूर्णम्। ओम श्री सरस्वती देव्यै नमः। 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 श्री सरस्वती देव्यै नमः। श्री सरस्वती रहस्य स्तोत्रमद्य करिष्ये नमः। नीहारहारगनसार सुधाकराभां कल्याणदां कनकचम्पकदामभूषां उत्तुङ्गपेनकुचकुम्भमनोहराङ्गीं वाणीं नमामि मनसा वचसा विभूत्यै या वेदान्तार्थतत्त्वैकस्वरूपा परमेश्वरी नामरूपात्मना व्यक्ता सा मां पातु सरस्वती या साङ्गोपाङ्गवेदेषु चतुर्ष्वेकैव जिगीयते अद्वैता ब्रह्मणः शक्तिः सा मां पातु सरस्वती या वर्णपदका पदवाक्यार्थ स्वरूपेणैव वर्तते अनादिनिधनानन्ता सा मां पातु सरस्वती अध्यात्ममधिदैवं च देवानां सम्यगीश्वरी प्रत्यगास्ये वदन्ती या सा मां पातु सरस्वती अन्तर्याम्यात्मना विश्वं त्रैलोक्यं यानि यच्छति
रुद्रादित्यादिरूपस्था सा मां पातु सरस्वती या प्रत्यग्दृष्टिभिर्जीवै जीवैर्यजमानानुभूयते व्यापिनी ज्ञप्तिरूपैका सा मां पातु सरस्वती नामजात्याभिर्वेदैरष्टधा कविकल्पिता निर्विकल्पात्मना व्यक्ता सा मां पातु सरस्वती व्यक्ता व्यक्तगिरा सर्वे वेदाद्यां जागरन्ति यां सर्वकामदुघादेनुः सा मां पातु सरस्वती यां विदित्वा किल बन्धं निर्मध्या किल वर्तनां योगी याति परं स्थानं सा मां पातु सरस्वती नामरूपात्मकं सर्वं यस्यामावेश्यतां पुनः अध्यायन्ति ब्रह्मरूपैका सा मां पातु सरस्वती चतुर्मुखमुखाम्बोजवनहंसवधूर्मम मानसे रमतां नित्यं सर्वशुक्ला सरस्वती नमस्ते शारदा देवी काश्मीरपुरवासिनी त्वामहं प्रार्थये नित्यं विद्यादानं च देहि मे अष्टसूत्रां कुशधर पाशपुस्तकधारिणी मुक्ताहार समायुक्ता वाचि तिष्ठतु मे सदा कंबुकंठे सुताम्रोष्टे सर्वाभरणभूषिता महासरस्वती देवी जिह्वाग्रे सन्निवेश्यतां या श्रद्धा धारणा मेधा वाग्देवी विधिवल्लभा भक्तजिह्वाग्रसदना समाधिगुणदायिनी नमामि यामिनीनाथा लेखालङ्कृतकुन्तलां भवानीं भवसन्ताप निर्वापणसुधा नदीं यः कवित्वं निरातङ्कं भुक्तिमुक्ति च वाञ्छते सोऽभ्यक्षीणां दशश्लोक्या नित्यं स्तौति सरस्वतीं तस्यैवं स्तुवतो नित्यं समभ्यक्ष्य सरस्वतीं भक्तिश्रद्धाभियुक्तस्य षण्मासात् प्रत्ययो भवेत् ततः प्रवर्तते वाणी स्वेच्छया ललिताक्षरा गद्यपद्यात्मकैः शब्दैरप्रमेयैर्विपक्षितैः अश्रुतो भुज्यते ग्रन्थः प्रायः सारस्वतः कविः इत्येवं निश्चयं विप्राः साहोवाच सरस्वती इति श्री सरस्वती रहस्यस्तोत्रं सम्पूर्णम्। ओं श्री सरस्वती देव्यै नमः। लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु। ओं శాంతి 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 స్వస్తి। ఈ సరస్వతి కవచాన్ని, ఈ సరస్వతి స్తోత్రాలను వింటూ ఉన్నట్టయితే ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది, విద్యాభివృద్ధి కలుగుతుంది, ఉన్నత విద్యాభిప్రాప్తి కలుగుతుంది, ఉన్నత ఉద్యోగ ప్రాప్తి కలుగుతుంది, పదవి కలుగుతుంది, ఒకటేమిటి సర్వం కలుగుతుంది, జ్ఞానాభివృద్ధి కలుగుతుంది, చదువు రానటువంటి వాళ్లకు చదువు వస్తుంది, మాటలు రానటువంటి వాళ్లకు మాటలు వస్తాయి. కాబట్టి ఈ స్తోత్రాలను ఉదయం మధ్యాహ్నం సాయంత్రం వింటూ ఉన్నట్టయితే ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది, మీ బిడ్డలకు విద్యాభివృద్ధి కలుగుతుంది. కాబట్టి మీ బిడ్డలకు వినిపిస్తూ మీరు వింటూ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి పొంది విద్యాభివృద్ధి కలగాలని కోరుకుంటూ ఆ సరస్వతి దేవి పాదాలకు నమస్కరిస్తూ శుభం భూయాత్.